श्रीशिवरक्षास्तोत्रम् श्रीगणेशाय नमः अस्य श्रीशिवरक्षास्तोत्रमन्त्रस्य श्री श्री याज्ञवर्ग्यऋषिः श्रीसदाशिवो देवता अनुष्टुप्छन्दः श्रीसदाशिवप्रीत्यर्थं शिवरक्षास्तोत्रजपे जपे विनियोगः चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पञ्चवक्त्र शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरः शिरः पातु बालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषण खं जगत्पति पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां शितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वदुरन्धरः भुजौ भो भारसंहर्ता करौ पातु पिना हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जय पातु कटिव्याघ्राजिनाम्बरः भक्तिनी पातु धीनाथ शरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणं करुणा सिन्धुः सर्वाङ्गानि सदाशिव एतां शिवबलोपेतां रक्षां यः सुकृति पठेत् स भुक्त्वा शिवसायुज्यमाप्नुयात् गृहभूतपिशाचाद्या त्रैलोके विचरन्ति ये दाशुफलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपते तस्य अवश्यं जगत्त्रयम् इमां नारायण स्वप्ने शिवरक्षां यथा आदिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् इति श्रीयाज्ञवल्क्यप्रोक्तं शिवरक्षास्तोत्रं सम्पूर्ण सदैव सर्वे जनाः सुखिनो भवन्तु